वागडाक्षरत्यर्थम् आत्मानायं च पादारविन्द्यो कमलारविन्द्यो श्रीसुप्तासनं गृहीन्मागो ह्रीः ॐ हिरण्यवर्णामरणीं चन्द्रदां चन्द्रामरन्महीं लक्ष्मीं जातवेदोमापः कामजातवेदकुलक्ष्मीं नवगामिनीं श्रियाम् हिरण्यं ध्येयमामशम्भुतं गुरुराणहं स्वपूर्वामृतमत्याहं स्थिनादप्रमोदिनीं श्रियं देवी पद्मये श्रीमादेवी चिदता कामसोऽस्मिन् हिरण्यप्राहारां मात्रां ज्वलन्तीं पुष्पान्धर्पयन्तीं पद्मे स्नामत्वन्ना ताम्रपत्ये श्रियं चन्द्रामृभासां श्रामन्तीं श्रीमोदारां धां पुनीं शनं लक्ष्मीनश्यां स्वाम्ने आदित्यवर्णे तपसोल्वा शबलान्दवशान्दमायान्दराख्या वाक्या लक्ष्मी मुगितमादर्शितेन्वन्नासः राजदुराष्कृतं ददातु मे हे सुस्तुवा श्यामलां ज्येष्ठां लक्ष्मीनाशनं सर्वं अन्तत्वारां दुरादर्शानुत्तपुष्टान्तरिक्षणीं ईश्वरीं सर्वभूतानां स्वाम्योत्पये श्रियं मनसः कामागुजं वासः सत्यं हि क्षणारूपन्यश्चेदामि सः सत्यमेन प्रजाभूता मयि सम्भगत्तमा श्रियं वासे मे कुले मातरमत्मानि आवासक्रिये वसमे कृते निषदेवी मातरं श्रियं वासे मे कुले अत्रां स्क्रीं मुष्टिं मिङ्लामत्मालिं चन्द्रामरन्महीं लक्ष्मीं जातवेदं मातः अत्रां स्क्रीं मुष्टिं स्वर्णामिमालिं सूर्यामरन्महीं लक्ष्मीं जातवेदमापः तां जातवेदलक्ष्मीं नगामि यस्यामरबुद्धं दास्यास्मान्निदयं पुरुषाणहं पद्मप्रिये पद्मिनि पद्मस्ते पद्मालये पद्माय दाक्षे विश्वप्रिये विष्णुमनोगुरे उत्पादमये सन्निधत्वाः ये जातश्रियान्याश्रिददातु श्रियं वशानामृतमरन्ति सत्यसंयोति श्रीयदत्सन्दत्तं श्रावकृतं सन्दत्तं सन्ति एवं वेदाः ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् शिवचकुंभ ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कावेरीबीज बराहर्वात्मे आत्मानायक्याय मंगलाय नमः आदित्यवायुपवलकटाक्षवंशम्